ईपीजी पाठशालायां भवतां भवतीनां च स्वागतम्। मम नाम रामराज उपाध्यायः। श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य पौरोहित्य विभागे उपाचार्योऽस्मि। अस्माकं विषयः विद्यते अथर्ववेदे चिकित्सा। अथर्ववेदे स्वास्थ्य विज्ञानम्, अथर्ववेदे रोगोपचार व्यवस्था सहित सर्वेषां संबंधितानां विषयाणां उपरि व्याख्यानं भविष्यति। अथर्ववेदे जे जे उपचार संबंधिताः विषयाः संति तेषां समेषां वर्णनं कथं विद्यते, अस्य कृते आदौ प्रस्तावना। ऋग्यजुसामथर्वाख्यांश्चतुरो वेदाः भवन्ति। वेदेष्वेषु चतुर्थस्थानम् अस्त्यथर्ववेदस्य। अस्य वेदस्य गृह्यसूत्रम् अस्ति कौशिकगृह्यसूत्रम्। कौशिकगृह्यसूत्रे यथा प्रतिपादिताः सन्ति गृह्यसंस्कारयुताः प्रक्रियाः, तथा अन्येषु गृह्यसूत्रेषु न दृश्यन्ते। यतो हि अत्रास्मिन् वेदे चिकित्सासम्बन्धिविषयाः वर्णिताः सन्ति। अन्येषु वेदेषु इमे विषयाः तथा न प्रतिपादिताः सन्ति यथा अथर्ववेदे सन्ति। अथर्ववेदस्य चिकित्साव्यवस्था अतीव सुदृढा वर्तते। वैतानश्रौतसूत्रस्य वर्णने एवम् आगच्छत्, अथर्ववेदस्य विषयः श्रौतयज्ञः नास्ति। अतः अस्याथर्ववेदस्य श्रौतसूत्रस्य ग्रन्थस्य आधारं कौशिकगृह्यसूत्रम् अस्ति। अर्थात् गृह्यसूत्रस्य रचनानन्तरं श्रौतसूत्रस्य रचना केवलम् अथर्ववेदे एव प्राप्यते। अतः सर्वे वदन्ति चिकित्सायाः आधारः मूलरूपेण अथर्ववेदे अस्ति। अत्रास्मिन् पाठे विशेषतया अथर्ववेदीया चिकित्साव्यवस्था विषयाः वर्णिताः भविष्यन्ति। शरीरमाद्यं खलु धर्मसाधनम् इत्यनेन वचनेन एवं सिद्ध्यति पुरुषार्थचतुष्टयानां प्राप्तये शरीरस्य रक्षणं सर्वप्रथमं भवेत्। शरीराभावे कानिचन कार्याणि अपि न भवितुं शक्नुवन्ति। तदर्थम् आवश्यकम् अस्ति शरीरं स्वस्थ्यं कथं भवेत्। एतादृशानाम् अन्येषां चिकित्सानां विधीनाम् अनुवर्णनम् अस्मिन् पाठे भविष्यति। स्वास्थ्यस्य महत्त्वम्। सर्वेषां जनानां जीवने स्वास्थ्यस्य महत्त्वम् अस्ति। एका प्रसिद्धा उक्तिरस्ति, स्वस्थ शरीरे एव स्वस्थ मस्तिष्को भवति। अथर्ववेदस्य नवमे मण्डले प्राप्यते यक्ष्माणां सर्वेषां विषं निरवोचहं तत। अर्थात् सर्वेषां रोगाणां विषं नष्टं भवेत्, तदा एव शरीरः स्वस्थो भवति। अथर्ववेदे प्राप्यते यदस्नासि यत्पिबसि धान्यं कृष्यापयः इत्यादि। यद् आद्यं यद् न आद्यं सर्वं ते अन्नम् अविषं कृणोमि उच्यते। कृष्याः यत् धान्यम् अश्नासि यत्पयः पिबसि, यत् आद्यम् अन्नं यत् अनाद्यम् अन्नं सर्वम् अविषं करोमि। अर्थात् कृषि द्वारा प्राप्तं यत् धान्यं भक्ष्यते, यत् पयादि दुग्धं जलं वा पीयते, आद्यम् अन्नं
अनाद्यम अन्नम वा सर्वम अविषम कुरु जेन अस्माकं शरीरं स्वस्थ्यं भवेत्। शरीरस्य अस्वास्थ्यस्य कारणम् अस्ति शरीरे विषस्योत्पत्तिः। अतः शरीरे विषस्योत्पत्तिर्मा भवेत्, अर्थात् शरीरः स्वस्थः स्यात्, इषितस्य पदार्थस्य भक्षणं शुद्धं कृत्वा क्रियेत् इति नियमः प्रतिपादितं कुर्वन्ति आचार्याः सुश्रुत महोदयाः। ते वदन्ति दूषितं जलं अग्न्योपरि उष्णकरणे सूर्यस्य आतपे तप्तकरणे निर्वापणक्रियाकरणे शुद्धं कर्तुं शक्यते। शरीरे अशुद्धस्य पदार्थस्य भक्षणं भवेत् इति स्वास्थ्यस्य कामनया न सेवेत्। शरीरे शुद्धस्य पदार्थस्य भक्षणम् एव स्यात्। अथर्ववेदे औषधिपरिचयः। अथर्ववेदस्य अष्टमे कांडे सप्तमे सूक्ते औषधीनां परिचयः प्राप्यते। यत्र वर्गीकरणं दृश्यते यथा आबभ्रवो याश्च शुक्रा रोहिणी ऋतपृष्णयः असिक्निः कृष्णा औषधीः सर्वा अच्छा वदामसि। अत्र औषधीनां वर्गीकरणं क्रियते। या बभ्रवः बभ्रुवर्णयुता औषधी, या शुक्रा शुभ्रवर्णयुता औषधी, या रोहिणी अर्थात रक्तवर्णा औषधी, या पृष्णय अर्थात चित्र विचित्र वर्णयुता औषधी, या असिक्नी अर्थात नीलवर्णयुता, या कृष्णवर्णयुताश्च सर्वा औषधयः अच्छा वदामसि सम्यक् ज्ञानं कृत्वा आदेशं करोमि। अत्र षट्सु वर्णेषु औषधीः विभक्तं क्रियते। बभ्रुवर्णयुता, शुभ्रवर्णयुता, रक्तवर्णयुता, चित्रविचित्रवर्णयुता, नीलवर्णयुता, कृष्णवर्णयुताश्च। अत्र वर्णानुसारेण औषधीनां विवरणं जातम्। अग्रे वनस्पतिस्वभावानुसारेण औषधीनां विवरणं क्रियते। प्रस्तृणति स्तम्भिनीरेकशृङ्गाः प्रतन्वतीरोषधी रावदामसि। अंशुमतीः काण्डिनीर्जा विशाखा वयामि ते वीरुधो वैश्वदेवीरुग्राः पुरुषजीवनी। अत्र प्रस्तृणति औषधी अर्थात् मूलतः शाखासु फलदाः यथा दाडिमः। स्तम्भिनी औषधी अर्थात् मूलतः एकैव स्तम्भरूपी वृक्षः यथा देवदारुः अशोकश्च। एकशृङ्गा एकमूला औषधी यथा अर्कः। प्रतन्वती औषधी अर्थात् प्रस्तारिता मूलयुता औषधी यथा ब्राह्मी। अंशुमती औषधी अर्थात् कंटकयुता औषधी यथा नागफणकटेल इत्यादयः। कांडिनी अर्थात् काण्डयुक्ता यथा सरकंडा इक्षु इत्यादयः। विशाखाः शाखाहीना खरजूर नारिकेलञ्च इमाः औषधयः समस्तदेवानां प्रभावैर्युक्ताः तीव्रगुणयुताः मनुष्यानां जीवनप्रदात्रः वनस्पतयः सन्ति। अत्र औषधीन् प्रस्तृणति स्तम्भिनी एकशृङ्गा प्रतन्वती अंशुमती काण्डिनी विशाखा इत्यादिषु सप्तसु विभागेषु विभक्तः सञ्जातः। अग्रे लिखते जीवलां नघारिषां जीवन्तीं औषधीमहं अरुन्धतीं मुन्नयन्तीं पुष्पां मधुमतीमिह हुवेस्मा अरिष्टतातये। अत्र औषधीनां गुणानुरूपेण वर्णनं क्रियते। जीवलां
जीवनदायिन्यौषधि जीवंतीम जीवन रक्षिका औषधि नघारिषाम नहानिकारकौषधि अरुंधतीम मर्मस्थलानां बलप्रदात्री उन्नयंतीम उन्नतकर्त्री गुणयुताम औषधि पुष्पाम पुष्पानां युता औषधि मधुमती मधुरसयुता औषधि च स्वीकरोमि। अनेन प्रकारेण अत्र सप्तविध औषधीनां विभागो दृश्यते। अत्र अथर्ववेदीय चिकित्सा शास्त्रे स्वामी ब्रह्ममुनि परिब्राजक महोदयः वर्गीकरणं कृत्वा प्रसिद्ध नाम पूर्वकं इत्थं लिखन्ति। अग्निः अत्र प्रसिद्ध नामस्ति चित्रकचिता औषधि चित्रकचिता औषधि। अस्या गुणधर्मः योनिदोषः गर्भसंस्रावः गर्भाशये हानिकरां कृमीणां विनाशिका। अङ्गः अस्याः प्रसिद्धनाम बोल औषधि। गुणधर्मः ज्वर विनाशिका। अजश्रृंगी अस्याः प्रसिद्धनाम मेढा सिंही। गुणधर्मः विष प्रभाव विनाशिका भूतोन्माद नासिका च। अथर्ववेदे नामस्ति अदिति प्रसिद्ध नाम पंचगव्यम। गुणधर्मः सर्प विष विनाशिका। वेदोक्त नाम अपामार्गः प्रसिद्ध नाम चिड़चिड़ा इति। गुणधर्मः मंदाग्नि अरुचिः ग्लानिः वमनं बंध्यात्वं। प्रसिद्ध नाम श्वेतपामार्गः संतान स्तंभनाम। वेदोक्त नाम अर्कः प्रसिद्ध नाम आक आकड़ावा। गुणधर्मः प्रजननेन्द्रिय वृद्धिकर्त्री। वेदोक्त नाम अर्जुन कांडः प्रसिद्ध नाम अर्जुन वृक्षः। गुणधर्मः आनुवांशिक रोगाणां विनाशकः। वेदोक्त नाम अश्वत्थ समित्थ प्रसिद्ध नाम समी वृक्षयुतो पीपल वृक्षः। गुणधर्मः गर्भस्थापन कारकः। वेदोक्त नाम अश्वारः प्रसिद्ध नाम कांसः। गुणधर्मः सर्प विषबन्धकावरोधी। वेदोक्त नाम असिनकी प्रसिद्ध नाम नीलिनी। गुणधर्मः श्वेतकुष्ठानां श्वेतकेशानां च विनाशिका। वेदोक्त नाम अञ्जनम् प्रसिद्ध नाम सूरमा। गुणधर्मः विषय भोगजन्य रोगाणां विनाशकः। वेदोक्त नाम आसुरी प्रसिद्ध नाम गौरसरसपः। गुणधर्मः गलितकुष्ठ नष्टकर्त्री। वेदोक्त नाम इन्द्रः प्रसिद्ध नाम इन्द्रायणः। गुणधर्मः समस्त सर्पाणां विषनाशकः। वेदोक्त नाम औक्षगन्धिः प्रसिद्ध नाम वृष्यगन्धा बला। गुणधर्मः विषतुल्य प्रभाव विनाशिका। वेदोक्त नाम औदुम्बर मणिः। गुणधर्मः प्रसिद्ध नाम गूलर वृक्षः। गुणधर्मः संतति प्रदाता औषधि। वेदोक्त नाम कन्या प्रसिद्ध नाम बृहद इलायची। गुणधर्मः सर्पविषनाशिका। वेदोक्त नाम कल्याणी प्रसिद्ध नाम मासपर्णी। गुणधर्मः कामशक्तिवर्धिका। वेदोक्त नाम कुष्ठः प्रसिद्ध नाम पर्वतीय कुष्ठः। गुणधर्मः शिरोरोग नेत्रांध्य रक्तदोष विनाशिका प्रसिद्ध। वेदोक्त नाम केशवर्धिनी प्रसिद्ध नाम भृंगराजः। गुणधर्मः कांति वृद्धि प्रदाता। वेदोक्त नाम गांधारी प्रसिद्ध नाम कचूरः। गुणधर्मः ज्वरनाशिका। अनेन प्रकारेण नैका औषधयः सन्ति समयाभावकारणात् अत्र
सर्वासाम औषधीनाम वर्णनम न क्रियते अथर्ववेदे रोग निदानम। अथर्ववेदीय चिकित्सा व्यवस्थायाम सर्वेषां रोगाणां विनिवारणार्थं उपायाः प्रतिपादिताः सन्ति। अत्र सर्वेषां रोगाणां प्रधानकारणं किमस्ति इति विचारः इत्थम् अस्ति। यो अभ्रजावा अश्चयुष्मो वनस्पतीन् सचतां पर्वतांश्च अथर्ववेदे प्राप्यते। अस्मिन् मन्त्रे कस्यापि रोगस्य त्रीणि कारणानि प्रदत्तानि सन्ति, अभ्रजा व्रातजा सुष्मश्च। अभ्रजा इत्युक्ते कफाधिक्के श्लेष्मा इत्यादीनां रोगाणाम् उत्पत्तिर्भवति। वातजा अर्थात् वायुद्वारा वाताधिक्के रोगाणाम् उत्पत्तिर्भवति। सुष्मः अर्थात् पित्तद्वारा रोगाणाम् उत्पत्तिर्भवति। सामान्यभाषायां वक्तुं शक्यते वातजा पित्तजा कफजा च व्याधेः त्रीणि कारणानि अथर्ववेदानुसारेण सन्ति। एतेषां रोगाणां विनाशनार्थं वनस्पतीनां सेवनं क्रियेत्। पर्वतेषु स्थितानां गन्धादीनामपि प्रयोगः कर्तुं शक्यते। तत् प्रथमत्वाक्षारीणाम् अर्थात् समस्तरोगेषु प्रधानः ज्वरः। अस्मिन् किं भवति इति अत्र अपि आचार्याः वदन्ति, ज्वरयति शरीराणि इति ज्वरः। स रोगाधिपतिर्नानातिर्यग्योनिषु च बहुविधैः शब्दैः अभिधीयते। सर्वप्राणभृतश्च सज्वरा एव जायन्ते, सज्वरा एव म्रियन्ते, सर्वप्राणभूता ज्वरा एव अन्ते प्राणानादत्ते। अत्र स्पष्टं करोति चरकाचार्यः, जीवस्योत्पत्तिः ज्वरेण सह भवति। वयं शृणुमः प्रायशः 95 डिग्री तापक्रमः शरीरस्य भवति एव, ततोधिकं यदा भवति तदा जनः ज्वरग्रस्ताः भवन्ति। ज्वरः तु 95 तापक्रमं पूर्वम् आसीत्, परं तेन काठिन्यं न भवत्। यदा 100 तापक्रमं भवति तदा वदन्ति बहु ज्वरोऽस्ति, उपायः करणीयः। अनेन प्रकारेण ज्वरयुक्तो जनो भवति। अथर्ववेदे ज्वरस्य बहूनि कारणानि प्रतिपादितानि सन्ति, परञ्च सर्वेषाम् अत्र वर्णनं न भवितुं शक्नोति, कानिचन कारणानि उक्तानि सन्ति। अथर्ववेदे एकः मन्त्रः प्राप्यते, ओको अस्य मूजवन्त ओको अस्य महावृषा यावज्जातस्तकमस्तावान् शिवन्निकेशन्योचरः। ओकः स्थानम्। अस्य ज्वरस्य मूजवन्तः बहुमूजवन्तप्रदेशे महावृषा अधिकवृष्टिः यावत् तावत् तावत् जातः जन्मः तावत् तावत् वह्निकेषु आच्छादितस्थलेषु न्योचरः नित्यसङ्गतिः। अत्र ज्वरोत्पत्ति मूजयुक्ते अथवा तृणवर्धिते क्षेत्रे, बहुवृष्टियुक्ते क्षेत्रे, वायुबाधिते क्षेत्रे, सूर्यरश्मिबाधिते क्षेत्रे च भवति। ऋतुज्वरोऽपि भवति। ऋतुपरिवर्तनं यदा भवति तदा तदनुकूलं शरीरस्य तापक्रमः भवेदेतदर्थं ऋतुज्वरो भवति।
ज्वरस्य बहूनि लक्षणानि सन्ति अत्र एकस्मिन्नेव मंत्रे ज्वरस्य लक्षणं प्रतिपाद्यते अग्नेरिवास्य दहते इति सुषुम्नेन उतेव मत्तो विलयन्न पायते अन्यमसमादिक्षतु कञ्चिद् व्रतस्य पूर्वधाय नमो अस्तु तक्मने अग्निरिवायं ज्वरः दहनं कुर्वन् आगच्छति मत्तः इव बिलपन् गच्छति यथा मदमत्तगजराजः चित्कारं कृत्वा गच्छति तदा गच्छत्ययं ज्वरः अथवा अपकारं कृत्वा शरीरे प्रसरति अस्य प्रसरणं तस्मिन् शरीरे अधिकं भवति यस्मिन् अव्रतो भवति अव्रत इत्युक्ते असंयमः अनियमो वा तापरूपी असमय ज्वराय न भवेत् अनेन प्रकारेण अथर्ववेदे बहवः संबंधिताः मन्त्राः सन्ति सर्वेषाम् अत्र वर्णनं न भवितुं शक्नोति अथर्ववेदे चिकित्सा विधानम् रोगाणां विनाशनार्थं चिकित्सा क्रियते येन कर्मणा रोगाणां विनाशः स्यात् तस्य कर्मणः संपादनं चिकित्सा शरीरं व्याधिमन्दिरम् इति लिखितमस्ति अस्मिन् शरीरे विविधानां रोगाणाम् उत्पत्तिर्भवितुं शक्नुवन्ति परञ्च तेषां रोगाणां विनाशनार्थं चिकित्सा क्रियते चिकित्सायाः बहुविधयः सन्ति तेषु किञ्चिद् अत्र प्रतिपादिताः सन्ति अथर्ववेदे आश्वासनचिकित्सा चिकित्साव्यवस्थासु प्रथमा व्यवस्था अस्ति आश्वासनचिकित्सा अस्मिन् चिकित्सकः आश्वासनं ददाति रुग्णान् जनान् अनया चिकित्सया लाभो भवति न वा इति अत्र विचार्यते सो अरिष्टं न मरिष्यसि न मरिष्यसि मा विभेहे न वै तत्र म्रियन्ते नोयन्तदमं तमः अस्मिन् मन्त्रे चिकित्सकान् निर्देशः अस्ति चिकित्सको वदति तमरुजः शीघ्रं दूरं गमिष्यति तमरुजः साध्यम् अस्ति असाध्यं नास्ति चिन्तां मा कुर्वन्तु भययुक्तं मा भवन्तु त्वं न मरिष्यसि रोगस्यास्य दुःखं शीघ्रं विनश्यति विश्वसन्त्वमहं शीघ्रं रोगमुक्तं करिष्यामि अनेन प्रकारेण कथनेनापि रोगीजनानां मस्तिष्के परिवर्तनं भवति रुग्णावस्थायां रोगीजनः सदैव रुजस्यैव चिन्तनं करोति तेन चिन्तनेन तस्य मनः अधिकाधिकं रुग्णं भवति यदा एवं चिन्तयति अहं शीघ्रं स्वस्थं भविष्यामि तर्हि तस्य मनः स्वस्थः भविष्यति अस्य प्रभावः शरीरोपर्यपि भवति एतावता आश्वासनम् इति अस्ति प्रथमा चिकित्सा अथर्ववेदस्य एकस्मिन् मन्त्रे स्ति यदि क्षतायुर्यदि वा परेतो यदि मृत्योरन्तिकं नीत एव अर्थात् यदि त्वं क्षतायुरसि तदपि चिन्तां मा कुर्वन्तु अहं मृत्युसमीपत अपि नयामि रोगी जनान् न केवलं चिकित्सके विश्वासः स्यात् अपि तु तस्याम् औषध्याम् अप्याश्वासनं भवेत् यथा अथर्ववेदे प्राप्यते उत त्वा मृत्योरौषधयः सोमराज्ञीरपि परन् अर्थात् यासाम् औषधीनां सेवनं त्वं करोषि सा परमाम् औषधिरस्ति जीवनतत्त्वप्रदायिनीयम् औषधी विद्यते महारसायनम् अस्ति शीघ्रातिशीघ्रं रोगमुक्तो भूत्वा त्वं स्वकीये कार्ये प्रवृत्तं भवितुं शक्नोति
अनेन प्रकारेण आश्वासनस्य अन्ये मन्त्राः अपि प्राप्यन्ते यथा आहारशमविदं त्वा पुनरागाः पुनर्नमः सर्वांगं सर्वं ते चक्षुः सर्वं आयुश्च ते विदं हस्ताभ्यां दशशाखाभ्यां जिह्वा वाचः पुरोगपि अनामयित्नुभ्यां हस्ताभ्यां ताभ्यां त्वाभिमृशामसि अंगभेदो अंगज्वरो यश्च ते हृदयामयः यक्ष्मास्येन इव प्राप्तदवाचा षाढपरस्तराम् अथर्ववेदे उपचार चिकित्सा आश्वासन चिकित्सा द्वारा चिकित्सकः रुग्ण जनस्य मनः स्थिरं करोति यदहं शीघ्रं स्वस्थं भविष्यामि उपचार चिकित्सार्थं मन्त्रः प्राप्यते आवतस्त आवतः परावतस्त आवतः अहीव भवमानुगा मा पूर्वाननुगाः पितरी नृशुं बधनामि ते दृढम् अस्मिन् मन्त्रे उपचारस्य नियमो विद्यते रोगीणां निकषासम्बन्धिनः दूरस्थसम्बन्धिनश्च तस्य पार्श्वे परिचर्यां कुर्वन्ति अनेन रुग्णः जनः सुखम् अनुभवति स सुखेन सर्वं वक्तुं शक्नोति तस्य मनसि तोषो भवति अयम् अस्ति अस्माकं पुत्रः आत्मीयः अस्ति अस्माकं कल्याणार्थम् एव यतते माता यतते पिता जामि भ्राता च सर्जतः प्रत्यक्षेव स्वभेखजं जरदिष्टिं कृणोमि त्वाम् रोगिणां पार्श्वे माता पिता भ्राता भगिनी च भवेयुः अनेन रुग्णः जनः अतीव सन्तुष्टं भूत्वा औषधिसेवनं करिष्यति अथर्ववेदे तु लिखितम् अस्ति एते एवं स्वकीयेन हस्तेन औषधिनिर्माणं करिष्यन्ति तत् कारणम् अस्ति एते औषधिनिर्माणसमयेऽपि चिन्तनं करिष्यन्ति अस्माकं पुत्रः पतिर्वा स्वस्थो भवेत् तस्य चिन्तनस्य प्रभावः औषध्याम् अपि आगच्छति तस्य औषधेः सेवनेन रुग्णः जनः स्वस्थः भवितुं शक्नोति सूर्यकिरणचिकित्सा सूर्यकिरणैः चिकित्साव्यवस्था विषये अथर्ववेदे विधानं प्राप्यते सूर्यरसमयः विषप्रभावानाकर्षितं कुर्वन्ति आधुनिकाः चिकित्सकाः वदन्ति शरीरे विटामिन् डी इत्यस्य तत्त्वस्य ह्रासः सञ्जातः सूर्यरश्मीनां सेवनं कुर्वन्तु अतः अथर्ववेदस्य प्रथमकाण्डस्य द्वाविंशतिसूक्ते सूर्यरश्मिविषयकाः मन्त्राः इत्थं प्राप्यन्ते अत्र एकः मन्त्रः दीयते अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वा परिदधमसि अत्र उदयतां सूर्यरश्मीनां सेवनस्य विधानं प्रतिपादयति ये सूर्यरश्मीनां सेवनं कुर्वन्ति ते हृदरोगात् पाण्डुरोगात् च मुक्तं भवन्ति प्रसन्नोपनिषदि आगच्छति प्राणः प्रजानाम् उदयत्ते स सूर्यः अर्थात् उदीयमानः सूर्यः प्रजानां प्राणः अस्ति प्राणशक्ति ददाति तदर्थं हृदये उष्मासञ्चारं कृत्वा रोगनिवारणं करोति इदं कर्म परित्वारोहितवर्णैः दीर्घायुत्वाय दधमसि यथा अयं रपाय सदथो अहरितो भुवत या रोहिणीर्देवत्या गावो या उतरोहिणीः रूपं रूपं वयो वयो ताभिष्ट्वा परिदधमसि
atharvavedasya sasthi kande trayashiti tame sukte surya kirana sambandhinaha mantraha itham prapyante apachitaha prapatata suparno vasate riva suryah krinotu veshajam chandrama vopokshato Aenneka Krishnaika Rohinadve Saravasam Agrabhamnama Viragni Rapetana Asutika Rama Yanya Pachita Prapatisyati Glauriti Prapatisyati Saglunto Nasishyati Atharva Vedi Jal Chikitsa Apsvantara Mritam Apsubhishajam Iti अथर्ववेदे लिखितम् अस्ति अस्यार्थोस्ति जलेषु अमृतम् अस्ति जलेषु जीवनदायिनी शक्तिर्विद्यते जलेषु भेषजम् अस्ति अथर्ववेदानुसारेण अप्सुमे सोमो अब्रवीत अन्तरविश्वानि भेषजा अत्र लिखितम् अस्ति जलेषु सर्वाण्यौषधयः सन्ति वेदे लिखितमस्ति आपः नित्याहारस्य वस्तु सन् प्राकृतिकचिकित्सायाः परमोपायः अस्ति अथर्ववेदस्य षष्ठे काण्डे सप्तपञ्चाशत्तमे सूक्ते प्राप्यते इदमिदवा उभेषजम् इदं रुद्रस्य भेषजम् येने सुमेकते जनाम शतशालाम पब्रवत जालासीना भिषिंचतो जालासीनो पसिंचतो जालासमुग्रम भीषजम तेननो मृड जीवसे अत्र लिखितमस्ति पूर्ण रूपेण जले स्नानम कुर्वन्तु जलेन एव प्रक्षालनम कुर्वन्तु जलम तीव्रम भेषजम अस्ति तेनाहम सुखी भवामि संचनो मयश्चनो माचनः किंचनामयतो क्षमारपम विश्वम नो अस्तु भेषजम सर्वम नो अस्तु भेषजम अथर्ववेदस्य षष्ठी कांडे चतुर्विंशतितमे सूक्ते जलस्य महत्त्वम् इत्थम् प्रतिपादितम् अस्ति हिमवतः प्रस्रवन्ति सिन्धौ समः संगमः आपोह मह्यं तद देवीर्ददन् हृद्द्योत भीषयम् यन्मे अस्योरादिद्योत पार्ष्ण्योः प्रपतोश्च जत आपस्तत् सर्वं निष्करन् विषजाम सुभिषतमाः अनेन प्रकारेण जल चिकित्सा संबंधिनः बहवः मंत्राः अथर्ववेदे प्राप्यन्ते अग्नि वायु होम चिकित्सा अग्निर् हिमस्य भेषजम् इति उक्त्वा यजुर्वेदे प्रतिपादितमस्ति हिमस्य औषधि अग्निरस्ति अथर्ववेदे अग्निस्कृणोतु भेषजम् इति उक्त्वा अग्निः स्वयमेव औषधि अस्ति इति प्राप्यते अग्नौ औषधिकारकाणां वस्तूनां निक्षेपणं कृत्वा उत्थितस्य धूम्रस्य सेवनेन रोगाः विनश्यन्ति वायुरपि औषधिस्वरूपी अस्ति ऋग्वेदे प्राप्यते मरुतो मारुतस्य न आभेषजस्य वहता सुदानकवः अस्यार्थो विद्यते हृदय संबंधी रोगाणां विनाशाय वायुः हितकारकम् अस्ति वायु आयुवर्धक अस्ति वायु रोगनाशक प्रक्रियाणां शरीरे संचरणं करोति अथर्ववेदस्य एकोनविंशतितमे कांडे अष्टत्रिंशत्तमे सूक्ते अग्निवायुहोमादिद्वारा चिकित्सा विषये विलिख्यते अथर्ववेदे शल्यचिकित्सा शल्यचिकित्सायां
अस्थीनां योजनार्थं व्रणानां पूरणार्थं आघातस्य समाप्त्यर्थं कर्माणि क्रियन्ते। बन्धनच्छेदनादि सर्वाणि कर्माणि शल्यचिकित्सायाम् आगच्छति। अथर्ववेदस्य चतुर्थकाण्डस्य द्वादशे सूक्ते सम्बन्धिताः मन्त्राः प्राप्यन्ते। रोहण्यसि रोहण्यस्थनश्चिन्तस्य रोहिणी रोहयेदमरुन्धति। रोहिणी व्रणानां पूरणार्थम् इयम् औषधि उपयुक्ता अस्ति। यत ते रिष्टम यत ते द्युत्तमस्ति पेष्ट्रन्त आत्मनि धाता तद भद्रया पुनः संदधत् परुषा परुः संते मज्जा मज्जा भवतु समुते परुषा परुः संते मांसस्य विश्रांस्तम समस्थ्यपि रोहतो। अथर्ववेदे कृमि चिकित्सा। शरीरांगेषु कृमीणाम् आक्रमणं मा भवेत्, एतदर्थं कृमिचिकित्सा क्रियते। अत्र अथर्ववेदस्य पञ्चम काण्डस्य 23वें सूक्ते 39वें सूक्ते च कृमिचिकित्सा विषयकाः मन्त्राः प्राप्यन्ते। यथा यो अस्यौ परिसर्पति यो नासे परिसर्पति दत्ताम यो मध्ये गच्छति तम कृमिं जम्भयामसि। स्वरूपौ दौ विरूपौ दौ कृष्णौ दौ रोहितौ दौ बभ्रुश्च बभ्रुकर्णश्च गृधः कोकश्च ते हताः। ये कृमयः सिति कक्षा ये कृष्णा सिति बाहवः। एके च विश्वरूपास्तान् कृमिं जम्भयामसि। अथर्ववेदे रोग चिकित्सा। अथर्ववेदे शरीरस्यांगानामनुसारेण चिकित्सा व्यवस्था प्रतिपादिता सन्ति। यथा केश संबंधितानां रोगाणां चिकित्सा, शिरो रोग चिकित्सा, मानसिक रोग चिकित्सा, क्रोध चिकित्सा, मोह शोक चिकित्सा, ईर्ष्या दोष रोग चिकित्सा, निद्रा रोग चिकित्सा, उन्माद रोग चिकित्सा, भूतोन्माद रोग चिकित्सा, नेत्र रोग चिकित्सा, अपस्मार रोग चिकित्सा, कांस रोग चिकित्सा, अपची गंडमाला चिकित्सा, हृदय रोग चिकित्सा, श्वास रोग चिकित्सा, राजयक्ष्मा रोग चिकित्सा, अग्निमांद रोग चिकित्सा इत्यादय सन्ति। अथर्ववेदस्य षष्ठकाण्डस्य 37वें सूक्ते विविधाः मन्त्राः प्राप्यन्ते। अनेन प्रकारेण अथर्ववेदे विपुला चिकित्सा व्यवस्था प्राप्यते। चिकित्सायाः प्रादुर्भावकः अस्त्ययम् अथर्ववेदः। मानवस्य शरीरः कथं स्वास्थ्यं भवेत्, स्वास्थ्य संबंधिताः सर्वे मूलभूत विषयाः अस्मिन् वेदे प्राप्यन्ते। अतः जनानां कृते आवश्यकम् अस्ति शरीरं स्वास्थ्यं भवेत्। तदभावे धर्मार्थकाममोक्षादिपुरुषार्थचतुष्टयानां प्राप्तिः न भवितुं शक्यते। शरीरमाद्यं खलु धर्मसाधनम् इति स्मृतिग्रन्थेषु प्रतिपादितम् अस्ति। एतावता शरीरः प्रथमं साधनम् अस्ति। अनेन कारणेन प्रथमं साधनं स्वास्थ्यं भवेत्, पुष्टं भवेत्, तस्मात् तस्याधारोपर्येव अन्येषां पुरुषार्थचतुष्टयादीनां प्राप्तिः भविष्यति। इति उक्त्वा अहं विरमामि। धन्यवादः।